संस्कृतसेविनः प्रियमित्राणि सादरम् अभिवादनं नमो नमः। नैनीताल जनपदस्थ पतलोटाक्ये राजकीय माध्यमिक विद्यालये संस्कृत प्रवक्तिपदे कार्यरतोऽहं भवदीयो हेमन्तः। मित्राणि, अत्यन्तं हर्षस्य विषयोऽयं यद् पूर्वस्मात् संस्थापितानि त्रीणि राष्ट्रीयसंस्कृतसंस्थानानि, तत्र च नवदेहलीस्थ राष्ट्रीयसंस्कृतसंस्थानं श्री लाल बहादुर शास्त्री विद्यापीठं, तिरुपतिस्थ राष्ट्रीयसंस्कृतसंस्थानं चेतानि त्रीणि एव राष्ट्रीयसंस्कृतसंस्थानानि अद्य आरभ्य केन्द्रीय विश्वविद्यालयत्वेन परिवर्धन्ते च। संस्कृतजगते गौरवास्पदमेतत्। एतत्कृते मोदी सर्वकारः तस्य मानवसंसाधनविकासमन्त्रीवर्यः डॉक्टर रमेशचन्द्र पोखरियाल महोदयश्च भूयो भूयो धन्यवादार्हाः। मित्राणि, तदानीन्तन सर्वकारेण एतेषां त्रयाणां राष्ट्रीयसंस्कृतसंस्थानानां स्थापना संस्कृतप्रचारप्रसारविकासैः समं राजभाषा हिंदी विकासाय अपि कृता आसीत्। 97-तमे वर्षे 1970 वर्षे नवदेहलीस्थ बहुपरिसरी राष्ट्रीयसंस्कृतसंस्थानस्य तु स्थापनायाः प्रमुखोद्देश्यं संस्कृतविकासेन सह हिन्दीभाषा विकासोऽपि आसीत्, यस्य वर्णनं भारतीयसंविधानम् 150-300 अनुच्छेदेऽपि प्राप्यते। 351 अनुच्छेदे। एतत् पुस्तकं वयम् अवलोकयामः, पठामः। डी डी बसु इत्यनेन विलिखितं वर्तते। भारतीयसंविधानस्य एतत् पुस्तकं वर्तते। अत्र वयम् अवलोकयितुं शक्नुमः। अत्र साक्षात् विलिखितं वर्तते, इस संबंध में संस्कृत को सर्वाधिक महत्व देते हुए हिंदी को समृद्ध करे। अनुच्छेद 351। 351तम अनुच्छेदस्य उद्देश्यं किं वर्तते? हिंदी की शब्दावली को समृद्ध करने के लिए संस्कृत भाषा में अनुसंधान के लिए अनुच्छेद 351 एक पृथक शाखा खोली जानी चाहिए। अर्थात 351 के अनुसार इनका कार्य तीव्र गति से होना चाहिए और जो शब्दावलियाँ निकाली जाएं उन्हें जनता को अल्प मूल्य पर दिया जाना चाहिए। इस संगठन की स्थापना से संस्कृत के विद्वानों को रोजगार प्राप्त होगा और संस्कृत के अध्ययन के लिए जो भी अभी तक अलाभकारी है उसको प्रोत्साहन मिलेगा। एतत् वर्णितं वर्तते। एतस्य उद्देश्य प्रपूर्तये एव अस्माकं राष्ट्रीयसंस्कृतसंस्थानस्य नवदेहलीस्थ बहुपरिसरी विश्वविद्यालयस्य स्थापना अभूत्। परं दुःखम् एतद् भवति, राष्ट्रीयसंस्कृतसंस्थानस्य यत् कार्यालयी कार्यं भवति सर्वमपि आङ्ग्लभाषामाध्यमेन भवति। यः कोऽपि पत्राचारः भवति सर्वमपि आङ्ग्लभाषामाध्यमेन सम्पाद्यते। एतत् अत्यन्तम् अहं विगतेभ्यः बहुभ्यः वर्षेभ्यः अत्यन्तं दुःखम् अनुभवामि। अहं बहुपरिसरी राष्ट्रीयसंस्कृतसंस्थानस्य लखनऊ परिसरात् स्वयमेव शिक्षाशास्त्री उपाधिमपि लब्धवान्, शोधोपाधिमपि लब्धवान्। ततः एव मया अधीतं। परम् एतत् सर्वदा दुःखं भवति यदा किमपि कश्चन अपि पत्राचारः सम्पाद्यते, क्रियते, ततः यदि प्रत्युत्तरं किमपि आगच्छति तत् आङ्ग्लभाषामाध्यमेन आगच्छति। एतत् सर्वथा एव अहं दुःखम् अनुभवामि। बहुत्र सोशल मीडिया इत्यादिषु अपि अहं बहुवारं अलिखम्। कुलपतये अपि अहं सन्देशं प्रेषितवान्। भवद्भिः संस्कृतभाषाभिवृद्धये, हिन्दीभाषाभिवृद्धये कार्यालयी कार्यं संस्कृतमाध्यमेन हिन्दीभाषामाध्यमेन किमर्थं न क्रियते? परं न भवति तदपि। विगततमे वर्षे 2017-18 7+8+2017 वर्षे मम विद्यालयस्य 5 छात्राणां छात्रवृत्तये तत्र चयनं जातं। ततः पत्रम् आगतं सर्वमपि आङ्ग्लभाषामाध्यमेन। मया किं कृतं? यद्यपि अहम् इंटर कॉलेज इत्यत्र कार्यरतो अस्मि, इंटर कॉलेज इत्यत्र तत्र किमपि तादृशः प्रभावः न भवति संस्कृतस्य, परं मया तदपि प्रधानाचार्य महोदयम् अहं निवेदितवान्, अहं संस्कृतभाषामाध्यमेन प्रपत्रं तत्र प्रेषयिष्यामि। मया संस्कृतभाषामाध्यमेन राष्ट्रीयसंस्कृतसंस्थानस्य मुख्यालयं प्रति पत्रं प्रेषितम्। एतदपि न जाने किम् अभवत्। अद्यारभ्य वर्षद्वयं व्यतीतं, ततः छात्रवृत्तिरेव न लब्धा मया। इदानीं मम छात्रैः मया वा मम विद्यालयेन वा ततः छात्रवृत्तिरेव न लब्धा मया। यतोहि किं, मया संस्कृतमाध्यमेन पत्रं प्रेषयन् तस्यैव प्रतिफलं स्यात् तत्। सर्वदा इदानीं मोदी सर्वकारेण केन्द्रीय विश्वविद्यालयत्वेन एतानि राष्ट्रीयसंस्कृतसंस्थानानि परिवर्तितानि। एतत् अत्यन्तं सुखदं। केभ्यः? सम्प्रति केभ्यः सुखदं? तत्रत्य कर्मचारिभ्यः, कुलपतिभ्यः,
आचार्येभ्यः छात्रेभ्यः वा एतेषां सर्वेषां कृते सुखदं कल्याणप्रदं। इदानीं यावत् मानित विश्वविद्यालयाः एते आसन्, इदानीं केन्द्रीयविश्वविद्यालयः, वयं केन्द्रीयविश्वविद्यालयस्य आचार्यः, अहं केन्द्रीयविश्वविद्यालयस्य कुलपतिः, वयं कर्मचारिणः, वयं छात्राः, एतत् कृते किञ्चित् कथने गौरवास्पदं। परं यद् उद्देश्यं वर्तते एतेषां केन्द्रीयविश्वविद्यालयानां राष्ट्रीयसंस्कृतसंस्थानानां यदि उद्देश्यं वर्तते तद् अस्ति संस्कृतभाषाप्रचारः, हिन्दीभाषाविकासः। यतो हि यः संस्कृतं सम्यक्तया जानाति स एव संस्कृतमपि उत्तमरीत्या ज्ञातुं प्रभवति। अतएव संविधाने निर्मातृभिः अपि अत्र विलिखितम् अस्ति यदि राजभाषा राष्ट्रभाषा हिंदी अभिवर्धनीया चेत् तर्हि संस्कृतस्य प्रभावः अपि अभिवर्धनीयः। एतदर्थम् अत्र पुस्तके संविधानस्य पुस्तके विलिखितम् अस्ति और संविधाने तत् सन्निहितम् अस्ति संविधान निर्मातृभिः। परम् इदानीं केन्द्रीय विश्वविद्यालयस्य यदा आदेशः प्रकाश्यते राष्ट्रीयसंस्कृत नवदेहलीस्थ राष्ट्रीयसंस्कृतसंस्थानस्य पत्रं मया अवलोकितं। यदा अद्य आरभ्य अर्थात् 30 अप्रैल दिनाङ्कात् केन्द्रीयविश्वविद्यालयत्वेन एतत् संस्थानं परिवर्तते। मुख्यालयतः यत् पत्रं प्रकाश्यते केन्द्रीयविश्वविद्यालयस्य तदपि आङ्ग्लभाषामाध्यमेन। इत्थं कथं संस्कृतस्य प्रचारः कथं विकासः भवितुमर्हति? हिन्दीभाषा विकासं तु त्यजन्तु। यद् मूलभूतम् अस्ति, यद् सारभूतम् अस्ति, यद् संस्थानस्य यद् उद्देश्यम् अस्ति तत् किमपि न प्रवर्तमानम् अस्ति। तो तर्हि किं प्रयोजनम् एतस्य केन्द्रीयविश्वविद्यालयस्य यदि एतादृशमेव कार्यं विधीयते आचर्यते भवद्भिः अस्माभिः सर्वैरपि? एतदर्थं सर्वे विनिवेद्यन्ते मया। अहमपि संस्कृतानुरागी, अहमपि संस्कृतसेवी, अहमपि संस्कृतशिक्षकः। एतत् कृते भवन्तः सर्वेपि विनिवेद्यन्ते राष्ट्रीयसंस्कृतसंस्थानस्य श्री लाल बहादुर राष्ट्रीयसंस्कृतसंस्थानस्य तिरुपति राष्ट्रीयसंस्कृतसंस्थानस्य कुलपतयः, आचार्याः, प्राध्यापकाः, सहप्राध्यापकाः, सहायक प्राध्यापकाः, विद्यार्थिनश्च सर्वेपि कर्मचारिणश्च विनिवेद्यन्ते। केवलं कुलपति महोदयः, आचार्याः केवलं मंचेषु भाषमाणेन किमपि न सिद्ध्यति। ओ संस्कृतभाषायाः विकासो भवतु, संस्कृतभाषायाः प्रचारो भवतु। भवन्तः कति जनाः स्वीय बालान् संस्कृतं पठितुम् अभिप्रेरयन्ति, कति बालान् पाठयन्ति, कति बालान् तत्र प्रविशन्ति। केवलं कथनमात्रेण न किमपि भवति महोदय। तो भवन्तः इदानीम् अद्य आरभ्य अद्य 30 अप्रैल दिनाङ्कः वर्तते। अद्य आरभ्य भवन्तः सर्वेपि केन्द्रीयविश्वविद्यालयस्य कुलपतयः, आचार्याः, कर्मचारिणः, छात्राश्च अभवन्। तो तर्हि अद्य आरभ्य भवन्तः सङ्कल्पं स्वीकुर्वन्तु। यद्यपि अहं कश्चन नेता नास्मि, अहं कश्चन वरिष्ठ अधिकारी नास्मि, परम् एकः संस्कृतसेवी संस्कृतछात्रः अहमस्मि। तदनुसारम् अहं विनिवेदयामि। भवन्तः सर्वेपि विनिवेद्यन्ते। अहं विनिवेदनं करोमि। अद्य आरभ्य भवन्तः सङ्कल्पं स्वीकुर्वन्तु। अस्माभिः सर्वमपि यत्किमपि कार्यं विधीयते क्रियते सर्वमपि संस्कृतमाध्यमेन करिष्यते उतवा हिन्दीभाषामाध्यमेन करिष्यते। तदेव भारतसर्वकारस्यापि इदानीम् उद्देश्यमस्ति। तदेव अस्माकं निशङ्कमहोदयस्य मानवसंसाधनविकासमन्त्रिणोपि उद्देश्यं वर्तते। मानवसंसाधनविकासमन्त्री महोदयेन तत्र सर्वमपि स्वीयमन्त्रालये हिन्दीभाषामाध्यमेन कार्यम् आरब्धं। तर्हि भवद्भिः संस्कृतसंस्थाने कुलपतिः भूत्वा, प्राध्यापको भूत्वा, कर्मचारी भूत्वा भवन्तः संस्कृतमाध्यमेन आदेशं न कर्तुं शक्नुवन्ति, हिन्दीभाषामाध्यमेन आदेशं न कर्तुं शक्नुवन्ति। भवन्तः आङ्ग्लभाषां एतावत् अधिकं आधिक्येन जानन्ति वा? संस्कृतं न जानन्ति, किमपि हिन्दीभाषां न जानन्ति। भवतु नाम दाक्षिणात्याः केचन वदन्ति दाक्षिणात्याः हिन्दीभाषां न जानन्ति। भवतु नाम हिन्दी संस्कृतमाध्यमेन भवतु। यद्यपि हिन्दीभाषां तु सर्वेपि जानन्ति, सर्वे एव जानन्ति, परं यदि नापि जानीयुः तत्र संस्कृतभाषामाध्यमेन भवतु पत्राचारः। तर्हि मुख्यालयस्य एतत् कर्तव्यं भवितव्यं।
अद्य आरभ्य एकः सङ्कल्पः भवद्भिः सर्वैरपि स्वीकर्तव्यः यद् अद्य आरभ्य अस्माभिः यत्किमपि कार्यं करिष्यते विधास्यते सर्वम् अपि संस्कृतमाध्यमेन विधास्यते, हिन्दीभाषामाध्यमेन विधास्यते। एतत् महोदय कुलपतिमहोदयः भवतां कृते एपि नवनियुक्तिमपि प्राप्स्यन्ति कुलपतित्वेन आगामिनि काले। तेपि सर्वे ये तत्र पङ्क्तौ सन्ति, अहमपि केन्द्रीयविश्वविद्यालयस्य कुलपतिं भवितुम् अर्हामि, राष्ट्रीयसंस्कृतसंस्थानस्य लालबहादुर शास्त्री विश्वविद्यालयस्य अथवा तिरुपतिराष्ट्रीयसंस्कृतसंस्थानस्य। भवन्तः सर्वेपि मम एतं सन्देशम् अद्य आरभ्य विनिवेदनपूर्वकं स्वीकुर्वन्तु, आचरन्तु च। यत्किमपि भवद्भिः कार्यं करिष्यते तत्सर्वमपि संस्कृत-हिन्दीभाषामाध्यमेन करिष्यते, आङ्ग्लभाषामाध्यमेन न। क्वचित् भवतु अमेरिकादेशे किमपि कार्यं विधीयमानमस्ति, कश्चन सम्पर्कः साधनीयः वर्तते, तत्र भवतु, नो चेत् भारते, सम्पूर्णेपि भारते मातृभाषामाध्यमेन संस्कृतभाषामाध्यमेन भवतु तत्कार्यं। तदेव केन्द्रीयविश्वविद्यालयस्य विश्वविद्यालयस्य साफल्यं वर्तते। नो चेत् केवलं शोधनपूर्तये वयं केन्द्रीयविश्वविद्यालयस्य कुलपतयः, वयं प्राध्यापकाः, वयं छात्राः, वयं कर्मचारिणः, एतावदेव संस्कृतस्य विकासः, संस्कृतस्य लाभः, संस्कृतरोजगाराभिवृद्धये, वृत्त्याभिवृद्धये किमपि नास्ति। तद् भवद्भिः सर्वैरपि चिन्तनीयं। मम एतद् निवेदनमस्ति। नमो नमः। यद् सर्वकारस्य यद् उद्देश्यम् अस्ति तद् उद्देश्यं साफल्यं प्रति यास्यति, एतद् मम अहम् आशान्वितः। एतदेव मम निवेदनमस्ति। भवतां सर्वेषां कृते मम पुनः नमस्कारः, धन्यवादः, नमो नमः।